ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदविश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसङ्ग्रहदीपिकां वन्दे गुरुं शिवं साम्बं दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देद् गुरुसमानताम्। एतावत्पर्यन्तं गुणसमानाधिकरणसत्ताभिन्नजातिमत्वस्य विवक्षितत्वात् इति द्रव्यसामान्यलक्षणम् उक्तं। तत्र पुनराशङ्का नन्वेवमपि एकं रूपं रसात् पृथक् इति व्यवहारात् रूपादावतिव्याप्तिरिति चेन्न इति। एवमपि एकं रूपं रसात् पृथक् तत्र एतादृशव्यवहारः दृश्यते। एकमेव रूपमस्ति कुत्रचित्, नाम एकस्मिन् पटे एकमेव रूपमस्ति इति वा, एतादृशं च रूपं च रसात् पृथक् इति अपि, अथवा मिलित्वापि एकं रूपं रसात् पृथक् इति वा व्यवहारः। एवं रूपेण यत्र व्यवहारः अस्ति अत्र किं विवक्षितमिति चेत् गुणे गुणः न भवति इति आशयेन खलु गुणसमानाधिकरणसत्ताभिन्नजातिमत्वम् इति उक्तम्। गुणसमानाधिकरणसत्ताभिन्नजातिः द्रव्यत्वजातिरेव भवति इति उक्तम्। किन्तु अत्र तु एकत्वम्, एकं रूपमित्यत्र एकत्वसङ्ख्याविशिष्टं रूपं, रसात् पृथक् इत्यत्र पृथक्त्व गुणवत्वम् अपि रूपे ज्ञायते। तर्हि अत्र कथं वा वक्तुं शक्यते इति आशयः। नाम गुणे गुणमस्ति खलु, गुणः अस्ति खलु, गुणं नाम किं, गुणः नाम प्रकृतिसङ्ख्या, तथा च एकत्वसङ्ख्या अस्ति खलु इति आशयः। तत्र शङ्कितुराशयः इति चेन्न एकार्थसमवायादेव तादृशव्यवहारोपपत्तौ गुणे गुणानङ्गीकारात् इति उच्यते। नाम अत्र एतादृश प्रतीतेः साधुता सम्पादनार्थम् अथवा प्रामाणिकता सम्पादनार्थं गुणे गुणस्य अङ्गीकारः इति नापेक्षते। तादृश नियमभङ्गस्य अपेक्षा नास्ति। किन्तु रूपं रूपात्मकगुणः यत्र अस्ति तत्रैव एकत्वसङ्ख्याप्यस्ति, अथवा अतः परम्परासम्बन्धेन तत्र गुणयोः रूपसङ्ख्ययोः सम्बन्धकल्पनेनैव तादृशप्रतीतिरुपपद्यते इति उच्यते। तस्य आशयः कः इत्युक्तौ यत्र रूपमस्ति तत्रैव एकत्वसङ्ख्या अस्ति, अतः गुणसमानाधिकरण नाम एकार्थसमवायात्, एकार्थे समवायसम्बन्धेन विद्यमानता इति अनेनैव अत्र गुणे एकत्वप्रतीतेः रसे एवमेव पृथक्त्वप्रतीतेश्च उपपत्तिः संभवति इति उच्यते। एकार्थसमवायादेव एकस्मिन्नर्थे समवायसम्बन्धेन सत्त्वात्, एकार्थसमवायात् नाम समवायसम्बन्धेन सत्त्वात्, तथा च समवायघटितसामानाधिकरण्यम्। समवायघटितसामानाधिकरण्यम् इत्यस्य कोऽर्थः समवायसम्बन्धेन सामानाधिकरण्यम् नाम तन्निष्ठ आधेयता निरूपित अधिकरणतावन्निष्ठ अधिकरणता निरूपित आधेयता खलु सामानाधिकरण्यं नाम। अत्र उभयत्रापि आधेयतायां समवायसम्बन्धावच्छिन्नत्वं यदा निवेश्यते तदा समवायघटितसामानाधिकरण्यम् इति उच्यते। गुणे गुणानङ्गीकारात् तथा च क्लिप्तेन समवायघटितसामानाधिकरण्येनैव गुणे गुणवत्ताव्यवहारोपपत्तौ तत्र अक्लुप्तगुणवत्वकल्पनं न सम्भवति गौरवादिति भावः। तथा च तदुच्यते समवायघटितसामानाधिकरण्यसम्बन्धेनैव तादृशप्रतीतेः साधुता सम्पादने सति नाम साधुता सम्पादनं शक्यते चेत् पुनः गुणे गुणस्य कल्पना व्यर्था, अतः गुणे गुणस्य कल्पना नाङ्गीक्रियते गौरवात्। नाम किं, कल्पना गौरवम् इत्यस्ति। यदि नैव अपेक्षते तर्हि गुणः कुत्र वर्तते इत्युक्तौ द्रव्ये एव वर्तते इति तावता भवति। यदि गुणेऽपि गुणः अस्ति चेत् पुनः
तत् अधिकं कल्पनीयमेव। अतः नियमः एवमेव भवति यत् गुणे गुणानङ्गीकारात् इति उच्यते। अनन्तरं किं समवायादेव तादृशव्यवहारो गुणे गुणानङ्गीकारात्। तदनन्तरं गुणान् विभजते रूपरसे इति, रूपरसगन्धस्पर्शे इत्यादिना। तर्हि तत्र रूपकर्म भिन्नत्व क्षम्यतां द्रव्यकर्म भिन्नत्वे सति सामान्यवान् गुणत्वजातिमान् वा इति गुणसामान्यलक्षणम्। तत्र समवायेन सामान्यवत्वं बोध्यं तेन कालिकासम्बन्धेन तद्वद्ध्वंसे नातिव्याप्तिः। नाम अत्र गुणत्व सामान्यवान् इत्युक्तं खलु। नाम प्रथमं लक्षणं किं द्रव्यकर्म भिन्नत्वे सति सामान्यवत्वं। सामान्यं नाम जातिः, जातिमत्वम् इति इदं गुणस्य लक्षणम् अथवा गुणत्वजातिमत्वं। सामान्यं कुत्र विद्यते? द्रव्यगुणकर्मसु त्रिषु सामान्यं विद्यते। अतः सामान्यवत्वम् इत्येतावन्मात्रमुच्यते चेत् द्रव्यकर्मणोरतिव्याप्तिः। अत एव द्रव्यकर्म भिन्नत्वे सति इति निवेशनम्। द्रव्यकर्म भिन्नत्वे सति इति भिन्नत्वमात्रोक्तौ सामान्यादीनामपि द्रव्यकर्म भिन्नत्वमस्ति इत्यतः सामान्यादिषु अतिव्याप्तिः, अतः सामान्यवत्वम्। सामान्यादिषु सामान्यं नास्ति, जातौ जातिर्नाङ्गीक्रियते इत्यतः किमर्थमिति अग्रे आगच्छति। अतः प्रकृते सामान्यवत्वम् इति निवेशनम् इति तस्य क्लुप्ततया सार्थक्यम् उच्यते। तदुत्तरम् अत्र सामान्यवत्वं नाम सामान्यनिष्ठ आधेयता निरूपित अधिकरणताश्रयत्वम्। अतः आधेयतायां पुनः समवायसम्बन्धावच्छिन्नत्वम् इत्यपि अत्र निवेश्यते। सामान्यवत्वं बोध्यं समवायेन सामान्यवत्वं बोध्यं तेन कालिकादिसम्बन्धेन तद्वति सामान्यवद्ध्वंसे नातिव्याप्तिः। नाम जन्यानां कालोपाधित्वं कालोपाधीनां कालत्वम् इति कश्चन नियमः अस्ति। तथा च जन्यानां पदार्थानां सर्वेषामपि कालिकसम्बन्धेन यत्किञ्चित् नाम सम्बन्धः नाम येन केनापि वा सम्बन्धः वक्तुं शक्यते कालिकसम्बन्धेन। अतः ध्वंसः जन्यः, यतः ध्वंसः जन्यः नाम उत्पद्यते, यद्यपि न नश्यति तथापि उत्पद्यते ध्वंसः। अतः सः कालोपाधिः नाम कालस्य कालरूपत्वम् इति आशयः। कालरूपता जन्यानाम् अङ्गीक्रियते, जन्यानां कालोपाधित्वं कालोपाधीनां कालत्वम् इति। तर्हि तस्यापि कालत्वम् अङ्गीक्रियते चेत् तत् कालिकसम्बन्धेन कस्याप्यधिकरणं भवितुमर्हति इत्याशयः। अतः ध्वंसस्य इदानीं कालोपाधित्वात् तत्रापि समवायसम्बन्धेन यत्किञ्चित् वर्तते इति वक्तुं शक्यते। तर्हि सामान्यमपि समवायसम्बन्धेन ध्वंसे वर्तते इति वक्तुं शक्यते इत्यतः तत्र इति सामान्यवत्वम् इति अत्र सामान्यनिष्ठाधेयतायां कालिकसम्बन्धावच्छिन्न आधेयता कालिकसम्बन्धावच्छिन्नत्वम् आदाय अतिव्याप्तिः स्यात्। तद्वारणार्थं समवायसम्बन्धावच्छिन्नत्वम् इति निवेशनीयम् इति उच्यते। लाघवादाः गुणत्वजातिमान्वेति। तर्हि इदानीम् एतावत्पर्यन्तं यल्लक्षणम् उक्तं तत् दलद्वयघटितमस्ति। अतः तदपेक्षया लघुलक्षणं भवति द्रव्यत्वजातिमत्वम् इति। तर्हि अत्र कश्चन क्लेशः अस्ति। किम् इति चेत् इदानीं किञ्चित् विचारे उक्तांशः अत्र स्मर्तव्यः भवति। लाघवादाः गुणत्वजातिमान् वेति। यद्यपि लक्षण लक्ष्यतावच्छेदकयोः अभेदः लक्षण लक्ष्यतावच्छेदकयोः। इदानीं गुणसामान्यस्य लक्षणं किं? गुणत्वजातिमत्वं नाम गुणत्वमेव तस्य लक्षणं। कस्य लक्षणमिदं? गुणस्य लक्षणं। तर्हि लक्ष्यतावच्छेदकं गुणत्वं। तर्हि लक्ष्यतावच्छेदकस्य लक्षणस्य च अभेदः इदानीं प्राप्तः। अभेदे सति कः क्लेशः इति चेत् तथापि लक्षणेन इतरभेदे साध्ये हेतौ साध्यसामानाधिकरण्यनिश्चयेऽपि हेतुधर्मितावच्छेदकसाध्यनिश्चयस्य अनियतत्वाभिप्रायेणेदं लक्षणमिति संक्षेपः। अत्र पश्यन्तु, अस्य वाक्यस्य बहु विवरणम् अपेक्षते।
इदानीं पूर्वम् उक्तं व्यावर्तकस्य लक्षणत्वे इति। तर्हि व्यावर्तकत्वं तत्र लक्षणेन अभिप्रेते वक्तव्यम् इत्युक्तौ लक्ष्यं पक्षीकृत्य लक्ष्येतरभेदः लक्षणेन साधनीयम् इति पूर्वम् आसीत् आगतमासीत्। तर्हि प्रकृतेपि यदि गुणत्वं यदि लक्षणं स्यात् तर्हि लक्ष्यं पक्षीकृत्य गुणः स्वेतरभिन्नः गुणत्वात् इति वक्तव्यम्। तर्हि तत्र व्याप्तिः परामर्शः कथं भवति इत्युक्तौ गुणेतर भेद व्यापक गुणत्व समानाधिकरण क्षम्यतां गुणत्व व्यापक इतर भेद समानाधिकरण गुणत्ववान् गुणः यदा हेतुः भवति गुणत्वं खलु अतः गुणत्वव्यापकत्वं साध्ये तत्सामानाधिकरण्यं पुनः हेतौ तद्वत्वम् इति खलु यथा धूमव्यापक वह्निसमानाधिकरण धूमवान् पर्वतः इति वह्निमान् धूमादित्यत्र परामर्शः तद्वत् गुणत्वव्यापक गुणेतर भेद समानाधिकरण गुणत्ववान् गुणः इति तत्र परामर्शः वक्तव्यः। अत्र यदा व्यापक सामानाधिकरण्यम् उच्यते नाम साध्य सामान नाम गुणेतर भेद सामानाधिकरण्यम् उच्यते तदा किं जातं तुल्यवित्तिवेद्यता इति कश्चन नियमः तुल्यवित्तिवेद्यता इति उच्यते। नाम किं यदि गुणे किं साध्य सामानाधिकरण्यं हेतौ गृहीतं चेत् हेतु सामानाधिकरण्यमपि साध्ये गृहीतम्। इदमेव आङ्ग्लभाषायां इदं फ्रेंच वा अथवा कस्यापि भाषायां भवति वैस वर्सा इति उच्यते। वैस वर्सा इति उच्यते। सम्बन्धः द्वयोर्मध्ये यदा उच्यते तदा यदि तुल्यगमनं भवति तुल्यं वक्तुं शक्यते इतस्ततः तर्हि तदानीम् एवं रीत्या भवति तुल्यवित्तिवेद्यता इति उच्यते। तुल्यवित्तिवेद्यता वित्ति नाम ज्ञानं नाम सामानाधिकरण्यं यदा स्वे गुणेतर भेद गुणत्वयोः सामानाधिकरण्यं यदा उच्यते तर्हि गुणेतर भेद निरूपितं सामानाधिकरण्यं यदा उच्यते तदा परस्परं सामानाधिकरण्यं भवति। तस्मिन् ज्ञाने उभयोः सामानाधिकरण्यं खलु विषयः। तर्हि गुणेतर भेद सामानाधिकरण्यं गुणत्वे चेत् गुणत्व सामानाधिकरण्यं गुणेतर भेदे इति तस्य आशयः भवति। तथा च किम् अत्र किम् अपेक्षते इत्युक्तौ साध्यं किं गुणेतर भेदः तत् सामानाधिकरण्यं गुणत्वरूप हेतौ गृह्यते वा न वा परामर्शदशायाम् इति चेत् गृह्यते। इदानीम् इति एवं गृहीतं चेत् गुणत्व सामानाधिकरण्यमपि गुणेतर भेदे गृह्यते। तेन किं भवति इत्युक्तौ यदा गुणत्व सामानाधिकरण्यं गुणेतर भेदे इत्युच्यते तर्हि तादृश सामानाधिकरण्येन कीदृश ज्ञानम् अभिप्रेतम् इत्युक्तौ अनुमित्यात्मकं ज्ञानं। गुणः गुणेतर भिन्नः इति यदा उच्यते गुणः इत्येव खलु अनुमितिः प्रकृते गुणः गुणेतर भिन्नः गुणत्वात् इति। तर्हि गुणः गुणेतर भिन्नः इति अनुमितिर्भवति। तर्हि गुणे गुणत्वं भासते तर्हि पक्षतावच्छेदकं गुणत्वं नाम इदानीं पक्षतावच्छेदकं गुणत्वं संजातं गुणेतर भेदे पक्षतावच्छेदकी भूत गुणत्व सामानाधिकरण्येन सामानाधिकरण्यं गृहीतं चेत् किं तस्य आशयः कः इत्युक्तौ गुणत्व विशिष्टे गुणे गुणेतर भेदः किं प्रकारतया भासते इत्याशयः। गुणत्व विशिष्ट विशेष्यक अथवा उद्देश्यक गुणेतर भेद विधेयक अनुमितिः पूर्वमेव सिद्धा इति उच्यते। परामर्श दशायामेव पूर्वमपि एतादृशमेव अन्यदेव किञ्चित् आगतमासीत्। तदानीं व्यावृत्तौ अतिव्याप्तिः यदा उच्यते व्यावृत्तेः व्यावर्तकत्वं नास्ति। किमर्थं पक्ष तत्र उक्तं खलु साध्यहेत्वोरैक्यं साध्यहेत्वोरैक्ये परामर्शकाले एव अनुमित्यात्मक सिद्धि अनुमितिः सिद्धेः संभवात् इति तत्र आगतं। तद्वदेव प्रकृतेपि
किन्तु अन्य विधया उच्यते अत्र रीतिर्भिन्ना किमिति चेत् पक्षतावच्छेदकावच्छेदेन साध्यसिद्धिः नाम पक्षतावच्छेदक अवच्छेदेन पक्षतावच्छेदक सामानाधिकरण्येन साध्यसिद्धिः इति इयम् अनुमितेः प्रागेव सिद्ध्यति इत्यतः पुनः सिद्धसाधनरूपदोषः भवति इति उच्यते। तेन किं भवति हेतोः व्यावर्तकत्वं न सिद्ध्यति। तर्हि व्यावर्तकमेव खलु लक्षणं भवितुमर्हति। तर्हि अयं हेतुः व्यावर्तकः न भवति। गुणत्वात्मक हेतुः व्यावर्तको न भवति। किमर्थं प्रकृते पक्षतावच्छेदक हेत्वोरैक्यात् अनुमितेः प्राक् परामर्शदशायामेव साध्यसामानाधिकरण्यं हेतौ गृहीतं चेत् हेतुसामानाधिकरण्यमपि साध्ये गृहीतमिव भवति। तेन च पक्षतावच्छेदकम् एवं हेतुश्च एकः एव। अतः पक्षतावच्छेदक सामानाधिकरण्येन साध्यसिद्धिः इति भवति इत्यतः अनुमिते प्रागेव साध्यं सिद्ध्यति इत्यतः सिद्धसाधनरूपदोषः अथवा सिद्धेः सत्वात् अनुमितिर्नोत्पद्यते। किमर्थं पूर्वमुक्तम् सिषाधैषा विरह विशिष्ट सिद्ध्य भाव पक्षता प्रकृते सिषाधैषा विरह विशिष्टा सिद्धिरेवास्ति इत्यतः प्रकृते अनुमितिः न स्यात्। अतः गुणत्वरूप हेतोः व्यावर्तकत्वं न संभवति इत्यतः गुणत्वजातिमत्वम् इति वक्तुं न शक्यते खलु इति आशंका भवेत् इति। एतावत्पर्यन्तं किमपि अवगतं वा? अवगतमेव भाति। अवगतमिवैव भाति वा? अवगतमिवैव भाति। भवतु। पुनः तर्हि एकवारं श्रवणं कर्तव्यम् इत्याशयः तस्य। अन्ततो गत्वा किमागतम् इत्युक्तौ तुल्यवित्तिवेद्यता इति एकः अंशः अत्र ज्ञातव्यः। अनन्तरं साध्यसिद्धिर्भवति। तर्हि अस्य हेतोः व्यावर्तकत्वं नास्ति इति एतावत्पर्यन्तं। व्यावर्तकत्वं नास्ति चेत् तर्हि इदं लक्षणं भवितुं नार्हति खलु इति आशंका स्यात्। तदेव अनेन उच्यते यद्यपि लक्षणलक्ष्यतावच्छेदकयोः अभेदः तथापि लक्षणेन इतरभेदे साध्ये हेतौ साध्यसामानाधिकरण्य निश्चयेपि इत्येत अनेन किम् उच्यते अनेन साध्यसिद्धिर्भवति। अतः हेतोः व्यावर्तकत्वं नास्ति खलु इति आशयः लभ्यते। तथापि हेतुधर्मितावच्छेदक साध्यनिश्चयस्य अनियतत्वाभिप्रायेण अस्य अंशस्य कः अर्थः इति ज्ञातव्यः। पूर्वमुक्तं खलु गुणेतर भेद सामानाधिकरण्यं यदि गुणत्वे गृहीतं तर्हि गुणत्व सामानाधिकरण्यमपि गुणेतर भेदे गृहीतं स्यात् तुल्यवित्तिवेद्यतया इति उक्तं खलु। इति अयमेकः पक्षः। नाम यस्मिन् पक्षे एतादृश तुल्यवित्तिवेद्यतया हेतुसामानाधिकरण्यं साध्ये गृहीतं किं साध्यसामानाधिकरण्यं साध्ये हेतौ गृहीतं चेत् हेतुसामानाधिकरण्यमपि साध्ये गृहीतं स्यात् इति पक्षः नाङ्गीक्रियते। यस्मिन् पक्षे नाङ्गीक्रियते अयम् अंशः तर्हि किं भवति अत्र अनुमितेः प्राक् सामानाधिकरण्येन साध्यसिद्धिः इत्येव न सम्भवति। अनुमितेः प्राक् सामानाधिकरण्येन साध्यसिद्धिः पक्षतावच्छेदक सामानाधिकरण्येन साध्यसिद्धिः इत्येव न सम्भवति इत्यतः प्रकृते सिद्धसाधनादिदोषः न भवति। अतः लक्षणलक्ष्यतावच्छेदकयोरैक्येपि न कश्चित् दोषः इति मतविशेषमादायैव प्रकृते गुणत्वजातिमत्वमित्यभिप्रेतम् इति उच्यते। एवम् अग्रेपि यत्र यत्र तत्तज्जातिमत्वं नाम कर्मत्वजातिमत्वं कर्मणः लक्षणमित्युक्तं चेदपि तत्रापि एवमेव रीत्या शङ्का समाधानं च तत्र विज्ञेयम् इति उच्यते। हेतुधर्मितावच्छेदकक साध्यनिश्चयस्य अनियतत्वाभिप्रायेणेदं लक्षणमिति संक्षेपः। अग्रेपि बोध्यं जातम्। अत्र एकः विषयः जातः। इदानीं गुणत्व जातिमान् वा इति उक्तं खलु। तत्र किञ्चिदुच्यते गुणत्वजातिः इति यदा उच्यते गुणत्वे जातित्वं कथं सिद्ध्यति। गुणत्वे
जातित्वं कथं सिद्ध्यति इति उच्यते। गुणत्व जाति सिद्धिस्तु गुणपदशक्यतावच्छेदकतयेति गुणदीधितौ भट्टाचार्याः। तर्हि तस्य अर्थः कः? गुणपदशक्यतावच्छेदकतया गुणत्वजातिस्सिद्ध्यति इति उच्यते। एवमेव रीत्या मुक्तावल्यादिषु जातिसिद्धिः तत्र तत्र द्रव्यत्वजातिसिद्धिस्तु इत्यादिकं तत्रापि ज्ञायते। तादृशाः एव अंशाः अत्रापि ज्ञायन्ते इदानीमेव। तर्हि अत्र किञ्चित् अपेक्षितं चेत् लेखन्यादिकं संस्थापितं चेत् लिखन्तु। अत्र अनुमानप्रयोगः कथं भवति इत्युच्यते। गुणनिष्ठा गुणपद शक्यता गुणपद निरूपिता क्षम्यतां गुणनिष्ठा गुणपद निरूपिता शक्यता किंचित् धर्मावच्छिन्ना शक्यतात्वात् घटनिष्ठ घटपद शक्यतावत् इति अनुमान प्रयोगः। पुनरुच्यते गुणनिष्ठा गुणपद निरूपिता शक्यता किंचित् धर्मावच्छिन्ना शक्यतात्वात् घटनिष्ठ घटपद निरूपित शक्यतावत् इति। अस्य आशयः कः इत्युक्तौ यदा अस्य पदस्य अत्र शक्तिः इत्यादिकं नाम घटपदस्य घटे शक्तिः पटपदस्य पटे शक्तिः इति यदा उच्यते तदा सः पदार्थः शक्यः भवति इति न्यायबोधन्यां ज्ञातम्। तर्हि शक्यश्चेत् तत्र शक्यतावच्छेदकम् इति किञ्चित् भवति। नाम केन रूपेण तत्र शक्यता तत्रापि लक्ष्यतावच्छेदकेन रूपेण इत्यादिकं यदा आगतं तदा उक्तमेव। शक्यतावच्छेदकं नाम लक्ष्यतावच्छेदकं नाम किं भवति इति। तथापि पुनरुच्यते केन रूपेण अयं पदार्थः शक्यः। यदा घटः घटपदशक्यः चेत् केन रूपेण द्रव्यत्वेन रूपेण न घटत्वेनैव रूपेण घटः घटपदशक्यः द्रव्यत्वेन रूपेण घटः द्रव्यपदस्य शक्यः भवति। घटः इति नास्ति द्रव्यत्वेन रूपेण इति यदा उच्यते तदा द्रव्यम् इत्येव भवति। अतः शक्यता कुत्र अस्ति? पदार्थे अस्ति। तादृश पदार्थनिष्ठा शक्यता किंचित् धर्मावच्छिन्ना नाम किंचित् धर्म पुरस्कारेणैव शक्यता तस्मिन् पदार्थे अंगीकार्या। अन्यथा घटपदेन तेन अन्यथा किं भवति? घटपदस्य घटे एव शक्तिः द्रव्ये न इत्यत्र किं नियामकम् इत्युक्तौ शक्यतावच्छेदकं तत्र नियामकम्। घटपदार्थनिष्ठा या घटपद निरूपिता शक्यता सा घटत्वावच्छिन्ना इति अवश्यं तत्र अंगीकर्तव्यम्। तर्हि किं जातं? शक्यतात्वम् इति अयं धर्मः शक्यतायां विद्यमानः। सर्व तत्तत् पदार्थनिष्ठ शक्यतायां विद्यमानः धर्मः भवति शक्यतात्वम्। इयञ्च शक्यता इति हेतुः शक्यता च किञ्चित् धर्मावच्छिन्ना भवति। कः सः धर्मः भवति इत्युक्तौ पदं किम् इति द्रष्टव्यम्। अत एव प्रकृते गुणनिष्ठा नाम गुणपदार्थनिष्ठा इत्याशयः। गुणपदार्थनिष्ठा या शक्यता अस्ति सापि किं निरूपिता? गुणपदनिरूपिता शक्यता। गुणपदार्थनिष्ठा या गुणपदनिरूपिता शक्यता सा किंचित् धर्मावच्छिन्ना भवति। कः सः धर्मः इत्युक्तौ गुणत्वम्। किंचित् धर्मावच्छिन्ना शक्यतात्वात् इत्यनेन अनुमान प्रयोगेण किंचित् धर्मावच्छिन्नत्वं गुणपदार्थनिष्ठ गुणपद निरूपितायां शक्यतायां सिद्ध्यति। कः सः धर्मः इति तदुत्तरं किंचित् धर्मावच्छिन्नत्वं सिद्ध्यति। तदुत्तरं कः सः धर्मः इति चेत् द्रव्यत्वं वा घटत्वं वा पटत्वं वा न भवितुमर्हति इति अन्येषां असंभव ज्ञानेन परिशेषाद् अवशिष्टः धर्मः कः तत्र भवितुमर्हति इत्युक्तौ गुणत्वं। स च गुणः नित्यमेकमनेकानुगतं भवति नाम नित्यं भवति। तच्च गुणत्वं नित्यं भवति एवं सर्वत्र गुणेषु विद्यमानः इत्यतः तस्य जातित्वं च सिद्ध्यति इति एवं रूपेण जातिः जातित्वं नाम गुणत्वे जातित्वम् इति गुणः गुणत्वं जातिः इति च एवं रूपेण अनुमान प्रयोगेण बहुत्र तदेव उच्यते। मुक्तावल्यादिष्वपि आगच्छति संयोग समवायिकारणतावच्छेदकतया द्रव्यत्वजातिस्सिद्ध्यति इत्यादिकं तत्र आगच्छति। अतः एवं रीत्या जातिसाधनं क्रियते। तर्हि अग्रे किञ्चित् जातिबाधकसंग्रहाणां इदमस्ति संक्षेपेण।
तस्य अग्रिमपाठे विवरणं भवतु। अतः अत्र एव स्थाप्यते अद्य।